वयं ग्रीष्मविरामकाले प्रशिक्षणशिबिराणि चालयामः। तत्र शिक्षकप्रशिक्षणशिबिरमपि भवति, भाषाबोधनस्य वर्गाः अपि भवन्ति। एतेषु वर्गेषु शिबिरेषु वयं प्रशिक्षकरूपेण, शिक्षकरूपेण, प्रबन्धकरूपेण ये वयं गच्छामः, तैः अस्माभिः तत्र का सज्जता करणीया, तत्र किं करणीयं, कथं भवितव्यम् इति एतेषु विषयेषु किञ्चित् वयं चिन्तयामः। प्रशिक्षणवर्गगमनात् पूर्वं निश्चितं भवति अहं प्रशिक्षकरूपेण गच्छामि वा प्रबन्धकरूपेण गच्छामि वा इति। ये प्रशिक्षकरूपेण गच्छेम, अस्माभिः ये विषयाः स्वीकरणीयाः इति सन्ति तेषु विषयेषु महती सज्जता करणीया। तद्विषये पुस्तकानाम् अध्ययनं, ज्येष्ठैः सह उपविश्य चर्चां कृत्वा बिन्दूनां सङ्ग्रहः, स्वयं च चिन्तनं, स्वस्य पुरातनटिप्पणीनाम् अवलोकनं कृत्वा पुनः नूतनतया टिप्पणीनिर्माणं, बिन्दूनां सङ्ग्रहः, विस्तरेण चिन्तनम्, अपि च एतद्वारं मया सः विषयः नूतनतया उपस्थापनीयः इति तद्विषये प्रयत्नः। एवं प्रकारेण स्वेन स्वीकरणीयस्य विषयस्य सम्बन्धे महती सज्जता करणीया। यदि वर्गे मया यदि एकघण्टा गोष्ठी स्वीकरणीया, तर्हि सः समयः मम एकघण्टा समयः इति एकविधं चिन्तनं जातम्। अपरविधं चिन्तनं किमित्युक्ते, वर्गे यदि 70 शिक्षार्थिनः भविष्यन्ति, प्रत्येकं शिक्षार्थिनः एकघण्टा समयः इति परिगण्यते, तर्हि 70 घण्टानां समयः, मम एकघण्टा समयः न, शिक्षार्थिनां 70 घण्टाः तत्र भवन्ति। अतः मया यत् एकघण्टायां यत् कथ्यते तत् एकघण्टा इति विषयः न, 70 घण्टाः इति मन्तव्यम्। अपि च 70 शिक्षार्थिनः स्वस्य अन्यकार्याणि परित्यज्य व्ययं कृत्वा कष्टानि सोढ्वा आगच्छन्ति। अतः तेभ्यः अस्माभिः अत्युत्तमं दातव्यम् इत्यपि अस्माकं चिन्तनं भवेत्। किञ्च वर्षस्य आरम्भस्य कार्यक्रमः एषः। अत्र आगताः कार्यकर्तारः शिक्षणं, प्रेरणां च प्राप्य गच्छन्ति। यत् ज्ञानम्, उत्साहं, प्रेरणाम्, ऊर्जां च प्राप्य गच्छन्ति, तेन तैः आवर्षं कार्यं करणीयम्। अतः यावदधिकं वयम् अत्र दातुं शक्नुमः अथवा यावदधिकं ते अत्र प्राप्तुं शक्नुवन्ति, तदनुपातेन तावदधिकं ते आवर्षं कार्यं कर्तुं शक्नुवन्ति। तस्मादपि अस्माभिः यदत्युत्तमं प्रदातुं शक्यते तदत्युत्तमं प्रदातव्यम् इति अनया दृष्ट्या अपि महत्तरा सज्जता करणीया। तत्र गतवर्षे एतमेव विषयम् अहं बोधितवान्, पूर्ववर्षेपि एतमेव विषयं बोधितवान्, इदानीमपि अहं तथैव वक्तुं शक्नोमि इति अस्माकं चिन्तनं भवितुमर्हति। तेन किञ्चित् सज्जतायां शैथिल्यं भवितुमर्हति, अतिविश्वासः भवितुमर्हति। तत्सर्वं यथा न भवेत्, तथा किञ्चित् गाम्भीर्यं धर्तव्यं, गाम्भीर्यं भवेत् अस्माकम्। अतः सज्जतायां न्यूनता न भवेत् इति द्रष्टव्यम्। पुनश्च गतवर्षेषु यान् विषयान् अहं स्वीकृतवान् तानेव विषयान् स्वीकरोमि इति भवितुमर्हति। तदपेक्षया एतस्मिन् वर्षे नूतनविषयं स्वीकरोमि इत्यपि प्रयत्नः भवितुमर्हति। गतवर्षे स्वीकृतं चेत् तमेव विषयम् एतस्मिन् वर्षे स्वीकरोति, तर्हि नूतनप्रकारेण उपस्थापयतु। नूतनमेव विषयं स्वीकरोति एतस्मिन् वर्षे, तर्हि अधिकां सज्जतां कृत्वा स्वीकरोतु। उदाहरणानि नूतनानि भवेयुः, सामग्री पाठ्योपकरणानि नूतनानि भवेयुः, उपस्थापनं नूतनं भवेत्, एवं नावीन्यं भवेत् इति प्रयत्नः भवतु। किञ्च
अत्र प्रशिक्षणवर्गे अहं केवलं न, अस्माकं प्रान्तस्य ये प्रशिक्षकाः सन्ति, प्रान्तस्य मुख्यभूतकार्यकर्तारश्च सन्ति, ते सर्वे अपि वर्गे पूर्णतः उपस्थिताः भवेयुः, आदिनम् उपस्थिताः भवेयुः, तत्रैव वासं कुर्युः इत्यपि एतत् महत्त्वपूर्णं। कश्चन प्रशिक्षकः यत्र वर्गः भवति तत्रैव तस्मिन्नेव नगरे तस्य गृहं स्यात्, अहं प्रातरागत्य रात्रौ गच्छामि इति सः चिन्तयेत्। अनन्यगत्या अनिवार्यं चेत् तथा करणीयं, सः भिन्नविषयः। परन्तु यावत् शक्यं सर्वः अपि तत्र वर्गे एव सर्वैः सह वासं कुर्यात् इति प्रयत्नः उत्तमः। तदा एव शिक्षार्थिनां प्रेरणा भवति। अपि च प्रमुखभूताः ज्येष्ठाः कार्यकर्तारः यदा तत्रैव वसन्ति, तेन तत्र सर्वेषां वर्गार्थिनां प्रेरणा अधिका भवति, वातावरणं सम्यक् भवति, अस्माकमपि कल्पना भवति किं प्रचलति किं न प्रचलति, नियन्त्रणं भवति। अपि च केऽपि दोषाः अभवन् तत्तत् समये तेषां परिष्कारः भवति। एवं बहुभिः कारणैः अस्माभिः प्रमुखैः सर्वैः वर्गे पूर्णतया उपस्थातव्यम्। एकैकः अन्यमार्गम् अनुसरति चेत् पुनः सर्वेपि अन्यथा चिन्तनस्य प्रारम्भं कुर्वन्ति। अतः सर्वेषु समानचिन्तनम् आनेतुं, समान उत्साहं वर्धयितुम् अपि अस्माभिः तत्र वर्गे एव भवितव्यम् इति, अपि च सर्वेषु दिनेषु तत्र भवितव्यम्, अन्यकार्याणि त्यक्त्वा अपि भवितव्यम् इति सर्वैः कार्यकर्तृभिः प्रयत्नः कर्तव्यः। पुनश्च वर्गे भित्तौ यद्यद् स्थाप्यते तत्रापि नावीन्यं भवेत्। यद्यपि पूर्ववर्षे स्थापितम् उत्तमम् अस्ति, एतस्मिन् वर्षे नूतनतया निर्माणं भवेत्। नूतनचित्राणि, नूतनसुभाषितानि, अपि च वर्गे शिक्षार्थिनां कृते प्रेरणा सत्रेषु भवति, भित्तिषु भवति, क्रीडासमये भवति, अनौपचारिकवार्तालापे भवति, गणेषु भवति, भिन्नभिन्नप्रकारेण भवति। सर्वथा अपि एवं 5वादनतः 10वादनपर्यन्तं सर्वस्मिन् समये सर्वेषु कार्यक्रमेषु सर्वेषु स्थानेषु सर्वैः सह च कथम् एकैकशिक्षार्थिनः शिक्षणं भवेत्, संस्कारः भवेत्, प्रेरणा भवेत् इति एतेषु 3 अंशेषु अपि अस्माकं विस्तृतं चिन्तनम् अपेक्षितं, गभीरं चिन्तनम् अपेक्षितम्। अपि च बहुधा प्रशिक्षणवर्गेषु पूर्ववर्षाणां ये अनुभवाः सन्ति, तेषाम् अनुभवानाम् एतस्मिन् वर्षे तत्र सम्बन्धः न भवति। चिन्तयतु, गतवर्षे वयं प्रशिक्षणवर्गान्ते समीक्षायोजनागोष्ठीं कृतवन्तः। तस्यां समीक्षायोजनागोष्ठ्यां, समीक्षायाम् अवलोकनगोष्ठ्यां वर्गस्य विषये भिन्नभिन्नमतानि आगतानि, अनुभवाः, एवं न करणीयमासीत्, एवं करणीयमासीत्, एतत् सर्वम्, एवं बहवः विषयाः आगताः, पूर्वमेव सज्जता करणीया आसीत् इति विषयः आगतः, अग्रिमवर्षे भिन्नप्रकारेण करणीयम् इति तत्र चिन्तनम् आगतम्, एवं सर्वं चिन्तितं भवति। केषुचित् प्रान्तेषु पूर्ववर्षस्य एतेषाम् अनुभवानाम् आधारेण एतस्मिन् वर्षे पुनश्चिन्तनं, तस्य वर्गस्य व्यवस्था, शिक्षणं सर्वं नूतनतया चिन्त्यते पूर्वाधारेण। परन्तु केषुचित् प्रान्तेषु पूर्ववर्षाणाम् अनुभवानाम् अवलोकनं न भवति। एवमपि उदाहरणानि सन्ति। एतस्मिन् वर्षे वयम् अस्माकं प्रान्ते पूर्ववर्षाणाम् अनुभवानाम् अपि एकवारं परिशीलनं कुर्मः। तदनुगुणम् एतस्मिन् वर्षे किं किं करणीयं तत् चिन्तयामः। अपि च प्रशिक्षणवर्गे भाषाशिक्षणं, भाषापाठनं कथम् इति तद्विषयकं शिक्षणं, कार्यविषयकं प्रशिक्षणं,
पुनश्च कार्यकर्तॄणाम् उत्साहवर्धनाय प्रेरणावर्धनाय विषयाः, अपि च संस्कृतभारत्याः सङ्घटनपरिचयः भवेत्, कार्यपद्धतेः परिचयः भवेत्, पुनश्च अस्माकं धारणानाम्, अस्माकं सिद्धान्तानाम्, उद्देशानाम्, आदर्शाणां, रीतिनीतीनां परिचयः भवेत्। यः शिक्षार्थी आगच्छति सः शिबिरचालनप्रशिक्षणार्थी स्यात् अथवा भाषाबोधनवर्गमागत्य भाषाशिक्षार्थी स्यात्, तत्र उभयोः अपि वर्गानन्तरं गत्वा मया किं करणीयम् इति स्पष्टचित्रं भवेत्। सः स्पष्टचित्रम् अपि च तदपेक्षितप्रेरणाञ्च प्राप्य गच्छेत्। तावद्दूरं गन्तुं वर्गात् पूर्वमपि वर्गाय ये आगच्छन्ति शिक्षार्थिनः, यदि वर्गात् मासपूर्वं शिक्षार्थिनां पञ्जीकरणव्यवस्था भवति तर्हि उत्तमं भवति, निश्चितं भवति के आगच्छन्ति इति स्पष्टता भवति। बहुषु प्रान्तेषु शिक्षार्थिनः वर्गम् आगत्य तत्र पञ्जीकरणं कुर्वन्ति। यदि शक्यते एतस्मिन् वर्षे प्रशिक्षणवर्गात् कतिचन दिनपूर्वमेव जालपुटमाध्यमेन अथवा कार्यकर्तॄणां माध्यमेन सर्वः अपि शिक्षार्थी स्वस्य नामाङ्कनं कुर्यात्, शुल्कं दद्यात्, पञ्जीकरणं कुर्यात् इति व्यवस्था भवति चेत् उत्तमं। तदर्थं प्रयत्नः क्रियताम्। यदि तथा निश्चयः भवति अथवा न भवति, तथापि शिक्षार्थिभिः सह पूर्वमेव वार्तालापः भवेत्। सः शिबिरचालनप्रशिक्षणार्थी भवेत् अथवा भाषाशिक्षार्थी भवेत्। तेन सह वर्गाय भवान् किमर्थं गच्छन् अस्ति इति विषये तस्मै स्पष्टचित्रं दातव्यं। वर्गं गत्वा भवान् तत्र अभ्यासं कृत्वा आगत्य पुनः कार्यं कुर्यात्। यः शिबिरचालनसमर्थः सः आगत्य शिबिरं चालयेत्। यः शिबिरं चालयितुं न शक्नोति सः यत्किञ्चित् संस्कृतसेवाकार्याणि कुर्यात्। तथा किञ्चित् कल्पनां दत्त्वा एतदर्थं भवान् वर्गे अपेक्षितं ज्ञानं, कौशलं, प्रेरणाञ्च प्राप्य आगच्छतु इति उक्त्वा सः प्रेषणीयः। वर्गस्य कल्पना अपि पूर्वमेव दातव्या। अपि च वर्गे अतिमहत्त्वपूर्णविषयः सर्वं संस्कृतेन भवति, अपि च संस्कृतवातावरणं भवेत्, सर्वः अपि संस्कृतेन व्यवहारं कुर्यात्, अन्यभाषाप्रयोगं न कुर्यात्। एतद्विषयेपि पूर्वमेव सः सूचनीयः। तथा अपि च इदानीम् एकस्मादेव स्थानात् त्रयः गच्छन्ति मिलित्वा, स्वाभाविकं त्रयः अधिकाधिककालं मिलित्वा उपविशन्ति, मिलित्वा अटन्ति, मिलित्वा चायं पिबन्ति, मिलित्वा भवन्ति, स्नेहः भवति, पूर्वपरिचयः, नूतनानां परिचयादिकं स्नेहम् इत्यादि कर्तुं न शक्नुवन्ति, स्वाभाविकमिदं। तथापि यदि वयं कल्पनां दत्त्वा प्रेषयितुं शक्नुमः, यावच्छक्यं भवन्तः पृथक् पृथक् तिष्ठन्तु, नूतनैः सह मिलन्तु, नूतनैः सह परिचयं करोतु, भोजनसमये प्रत्येकभोजनसमये प्रतिदिनं प्रतिभोजनं नूतनजनस्य पार्श्वे उपवेष्टव्यं, प्रतिचायं प्रतिक्रीडा नूतनेन सह सम्बन्धः करणीयः, वार्ता करणीया। एवम् एतादृशीं कल्पनां दत्त्वा प्रेषयामः। वर्गे कथं भवितव्यम् इत्यपि तथा भूयते चेत् भवान् कथम् अधिकं प्राप्तुं शक्नोति इति उद्देशमपि वदामः। तदा प्रथमदिनतः प्रथमक्षणतः सः शिक्षार्थी अधिकं प्राप्तुं शक्नोति। एवं पूर्वमेव तस्मै किं किं वक्तव्यं, कथं सः सज्जीकृत्य प्रेषणीयः इति एतद्विषये अपि अस्माभिः चिन्तनं करणीयं। पुनश्च पुस्तकानि कानि तेन नेतव्यानि, अथवा तत्र एतानि पुस्तकानि भवन्ति, भवान् क्रीणातु इति कथनं, किं पुस्तकं क्रेतव्यम् इति कल्पनादानं,
अधिकपुस्तकानि यतः सः क्रीणीयात् तथा भवान् तदर्थं धनमपि नयतु इति कथनम्, एवं लघु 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 विषयाः। परन्तु एतादृशान् लघुविषयान् यावदधिकं वयं तान् शिक्षार्थिनः वदामः तावान् लाभः भवति। सो एवं वस्तुतः वर्गात् पूर्वं किं किं करणीयं शिक्षार्थिनां दृष्ट्या, स्वस्य सज्जता दृष्ट्या, वर्गस्य सम्पूर्ण आयोजनदृष्ट्या बहु चिन्तनं करणीयं। वस्तुतः युद्धं सर्वदा किञ्चित् कालमेव भवति। अर्धघण्टा, एकघण्टा, एकदिनं युद्धं भवति। परन्तु तस्य अर्धघण्टायाः अथवा एकघण्टायाः एकदिनस्य युद्धार्थं सज्जता 5 वर्षाणि 10 वर्षाणि भवन्ति। कश्चन इदानीं मल्लयुद्धकुस्तीपटुः भवति, तत्र कुस्ती इति अथवा मल्लयुद्धम् इति यत् कथ्यते तत् 20 निमेषाणां भवति इति चिन्तयतु। परन्तु तद् 20 निमेषाणां तत् कर्तुं सः 20 मासान् यावत् अखाडामध्ये सज्जतां करोति। प्रशिक्षणवर्गविषयेपि अस्माभिः प्रशिक्षकैः प्रबन्धकैः तथा चिन्तनं करणीयं। 10 दिनानां तत्र शिक्षणं, तदर्थं मया सज्जता 10 सप्ताहेषु सज्जता करणीया। तर्हि 10 दिनानां तत्र अहं सत्राणि 10 एव स्वीकरोमि, परन्तु प्रतिसत्रं 1 घण्टा शिक्षणाय मया 10 घण्टानां सज्जता करणीया। अनया रीत्या यदि वयं चिन्तयामः, एतस्मिन् वर्षे अस्माकं प्रान्तस्य प्रशिक्षणवर्गं वयं बहु प्रभाविनं कर्तुं शक्नुमः। पुनश्च वर्गे अपि वयं कथं भवामः? बहुधा किं भवति, अस्माकं सत्र यदा अस्ति तदा वयं गच्छामः, अस्माकं सत्रं नास्ति, अन्यः कोऽपि सत्रं स्वीकरोति, वयं किं तस्मिन् सत्रे उपविशामः? वयं प्रशिक्षणप्रकोष्ठे उपविशामः अथवा अन्यत् किमपि कार्यं कुर्वन्तः भवामः? एवं न। वस्तुतः आरम्भवर्षेषु अस्माकं प्रशिक्षणवर्गाणां, सम्भाषणशिबिराणां, कार्याणां विकासः किमर्थम् अभवत् इति चिन्तयति चेत् एकः विषयः, 10-12 वर्षाणि यावत् आरम्भवर्षेषु प्रतिसत्रं, प्रतिकार्यक्रमं, प्रतिगोष्ठी सर्वे अपि उपविशन्ति स्म। एकमेव सम्भाषणस्य महत्त्वम् इति एकमेव विषयं वयं कति शतवारं श्रुतवन्तः वयं न जानीमः, सर्वेपि। प्रत्येकवारमपि श्रवणसमये उपस्थापने नूतनप्रयत्नः भवति, तदनन्तरं परस्परं चर्चा भवति, अद्य एष एक नूतनबिन्दुः आगतः, अथवा अद्य उदाहरणं भिन्नम् आसीत्, सम्यक् आसीत्, अथवा अद्य तत्र भिन्नप्रकारेण कथितवान्, सम्यक् अभवत्, एवं सर्वं विचारविनिमयः भवति, लाभः भवति। अथवा अपरस्य भाषणश्रवणसमये मम चिन्तनम् इतोपि परिष्कृतं भवति, विकसितं भवति, मम मनसि नूतन उदाहरणानि उत्पद्यन्ते। एवं मम इदानीं तत्र उपविशामि चेत् लाभः मम लाभः, इतरेषामपि लाभः भवति, ममापि लाभः भवति, मम चिन्तनं परिष्कृतं भवति, मम चिन्तनम् इतोपि संवर्धते, अतः अपि उपवेष्टव्यं। पुनश्च शिक्षार्थिनां दृष्ट्या अपि यदा कश्चन एकः नूतनः कार्यकर्ता सः अद्य गोष्ठीं स्वीकरोति, वयं सर्वे ज्येष्ठकार्यकर्तारः, वयम् एतद् भाषणं स्वयं वयमेव 50 वारम् एतद् भाषणं कृतवन्तः स्याम। अत्र मया श्रोतव्यं किमस्ति, मम एव सः छात्रः, अहमेव तस्य प्रशिक्षणं कृतवान्, अहमेव एतं विषयं तं बोधितवान्, सः इदानीं भाषणं करोति, मया श्रोतव्यं किमस्ति, अहं जानामि सः किं वदति इति, अहम् अन्यत्र उपविशामि इति चिन्तयामि चेत् भवतु, समाप्तं। परन्तु तथा न, अहं तत्र उपविशामि, सत्रे उपविश्य भाषणं शृणोमि, तदा शिक्षार्थिनामपि गाम्भीर्यम् अधिकं भवति। अस्माकं ज्येष्ठः एषः अपि आगत्य उपविशति, शृणोति, तदा अन्ये शिक्षार्थिनः अपि
अधिकेन अवधानेन अन्य सर्वेषां प्रबन्धकानां शिक्षकाणाम् अपि गाम्भीर्यम् अधिकं भवति। एवं सर्वे सन्ति इत्यस्यैव महत्त्वं भिन्नम्। अतः अपि अस्माभिः सर्वेषु सत्रेषु उपवेष्टव्यं। शिक्षणप्रकोष्ठे शयनं कुर्वता, जल्पनं कुर्वता कालयापनं न भवतु। नाम अग्रिमसत्रे मम गोष्ठी अस्ति, मया सज्जता करणीया, तर्हि तदर्थमहम् उपविशामि, प्रकोष्ठे अस्मि, चिन्ता नास्ति। अन्यथा मया सर्वेषु सत्रेषु उपवेष्टव्यं, सर्वत्र भागः स्वीकरणीयः। किमर्थम् इति तस्य अपरम् उद्देश्यं वदामि। इदानीं किं भवति अथवा बहुधा किं भवति, सत्रेषु गोष्ठी स्वीकरणानन्तरं तस्य सत्रस्य विषयाणां सम्बन्धे पुनः शिक्षार्थिभिः सह एकैकेन सह चर्चा न भवति। आदर्शरूपं किम् इत्युक्ते, एकस्मिन् विषये गोष्ठ्याः अनन्तरं, सत्रस्वीकरणानन्तरं सर्वैः प्रबन्धकैः, सर्वैः अन्यैः शिक्षकैः एकैकशिक्षार्थिना सह अनौपचारिकरूपेण वार्ता करणीया। वार्तां कृत्वा पूर्वतनगोष्ठीनां ये बिन्दवः सन्ति तेषां पुनः चर्चा करणीया। तदपि तामपि चर्चां भिन्नभिन्नप्रकारेण प्रवर्तयितुं शक्नोति। कथमासीत् इति प्रश्नं करोति, तत्र कः बिन्दुः भवते अरोचत इति तं पृच्छति, अथवा भवानेव वदति सः अद्य एतं विषयम् अनया रीत्या उपस्थापितवान्, एवं विवरणं कृतवान्, मह्यं बहु अरोचत इति एवं प्रकारेण, अथवा सः एवम् उक्तवान् किल, तद् भवान् अवगतवान् वा इति पृच्छति। अथवा अस्मिन् विषये सः किम् उदाहरणम् उक्तवान् भवान् स्मरति वा, अहं विस्मृतवान् इति भवान् यद्यपि स्मरति, सः वाचयितव्य, अतः तं पृच्छति। एवं भिन्नभिन्नपद्धत्या तेन सह पूर्वतनसत्रविषये चर्चां कृत्वा तस्य पुनस्मरणं कारयितुं शक्नोति। यदि तेन न अवगतं पुनः अवगमयितुं शक्नोति। यदि तस्य स्पष्टं न जातं तर्हि स्पष्टीकरणं कारयितुं शक्नोति। संशयाः सन्ति तेषां निवारणं कारयितुं शक्नोति। एवं करोति चेत् सः विषयः तस्य मनसि दृढतया प्रविशति, स्थायी भवति। अतः अपि यदि अनौपचारिकवार्तालापादिकं करणीयं, सः इतोपि बोधनीयः। सर्वैः शिक्षार्थिभिः सह एतत् कार्यं करणीयं चेत् बहवः प्रशिक्षकाः, प्रबन्धकाः अपेक्षिताः, अतः सर्वैः उपवेष्टव्यं भवति। अपि उपविशति चेदेव तद्विषये एतत् सर्वं कारयितुं शक्यते। अतः अपि अस्माभिः सर्वेषु सत्रेषु उपवेष्टव्यम् इति। एवं प्रशिक्षणवर्गे सर्वेषु सत्रेषु उपविशामः, विरामकाले सर्वैः सह वार्तालापं कुर्मः, उत्साहेन तिष्ठामः। यदि वयम् उत्साहेन तिष्ठामः, शिक्षार्थिनः अपि उत्साहेन भवन्ति, विनोदं कुर्वन्तः भवामः। संस्कृतेन वस्तुतः अस्माभिः सर्वैः सह सम्भाषणं करणीयमित्येव इति नास्ति। परिचयः अस्ति, स किं कथम् इत्यादि ज्ञायते, तथापि संस्कृतवातावरणं निर्मातव्यं, तत्र संस्कृतं प्रतिध्वनितं जायमानं स्यात्। आदिनं सत्रेतरसमये संस्कृतकोलाहलः जायमानः स्यात्। प्रातरारभ्य रात्रिपर्यन्तं मौनवातावरणं न, संस्कृतभाषा सम्भाषण वातावरणं स्यात्। संस्कृतवाक्यानां प्रतिध्वनिः जायमाना स्यात्। एवं संस्कृतं तत्र श्रुतिपथम् आगच्छेत्। यः कोऽपि बहिस्तात् वर्गस्थानम् आगच्छति, अनुक्षणं सः निरन्तरं तस्य कर्णयोः संस्कृतवाक्यानि, संस्कृतजल्पनं, संस्कृतसम्भाषणं, संस्कृतकोलाहलः प्रविशेत्। तथा वातावरणनिर्माणाय अस्माभिः प्रबन्धकैः, प्रशिक्षकैः एव प्रयत्नः कर्तव्यः। शिक्षार्थिनः नूतनाः, तेषां धैर्यं न भवति, अथवा ज्ञानं न भवति, इत्यादि समस्याः। अतः तदर्थमपि अस्माभिः प्रयत्नः कर्तव्यः। अपि च यत् वदामः, श्रुत्वा उक्त्वा भाषाभ्यासः भवति इति, शिक्षार्थिनः तु अधिकं वक्तुं न शक्नुवन्ति। सत्रे केवलं ते शृण्वन्ति, तन्न सत्रे तु तत्र तेषाम् अवधानं विषये भवति, न तु भाषायाम्। अपि च तत्र तु वैचारिकवाक्यानि भवन्ति, सम्भाषणवाक्यानि न।
अनौपचारिकरूपेण विरामकाले सत्र अवधि मध्यकाले यः वार्तालापः भवति सः तेन वार्तालापेन तेषां व्यावहारिकवाक्यानां श्रवणं भवति, अभ्यासः भवति। तदर्थम् अपि अस्माभिः विरामकाले आदिनं शिक्षार्थिभिः सह मिलद्भिः भवितव्यम्, इतस्ततः अटद्भिः भवितव्यं, संस्कृतेन उच्चैः भाषद्भिः भवितव्यं, भाषमाणैः भवितव्यम्। एवं प्रकारेण अस्माभिः सर्वस्मिन्नपि समये तत्र अवधानपूर्वकं, प्रयत्नपूर्वकं, श्रमपूर्वकं संस्कृतवातावरणनिर्माणं करणीयं भवति। सोऽपि एकः विषयः। एतद् इतोपि अधिकं भवेत्। इदानीं यत् जायमानमस्ति तत् अपर्याप्तं। तद्विषये अपि च तत्र भित्तेः अपि इदानीं सम्पूर्ण उपयोगः न भवति। प्रशिक्षणवर्गे यत्र एवं किञ्चित् प्रतिदिनं सुभाषितानि, अमृतवचनानि कतिचन एवं स्थाप्यन्ते भित्तौ, तत्र निर्दिष्टस्थानं भवति, तत्र केवलं भवति। अनन्तरं वाक्यानि, कतिचन फलकानि, वस्त्रफलकानि वा अथवा प्रेरणावाक्यानि लिखित्वा स्थापितानि भवन्ति। तानि 10 दिनानि तत्रैव तथैव तानि एव तिष्ठन्ति। कतिचन 10 दिनानि अपि तिष्ठन्तु नाम उत्तमं, परन्तु सर्वाणि अपि 10 दिनानि अपि भवेयुः इति न सन्ति। नूतनं स्थापयितुं शक्यते, नूतनं स्थापनीयमपि। अपि च भित्तयः कति भवन्ति प्रशिक्षणवर्गस्थाने, सर्वासां भित्तीनाम् इदानीम् उपयोगः अस्माभिः क्रियमाणः नास्ति। स्थलं तत्र अप्रयुक्तं तथैव तिष्ठति। वयं प्रयत्नं कृत्वा सर्वभित्तीनां प्रयोगं कुर्मः, किमपि रिक्तं स्थलं न स्थापयामः, तथा उपयोगः भवितुमर्हति वा? तदर्थं पूर्वसज्जतां कुर्मश्चेत् कर्तुं शक्यते। एवं यदि वयं चिन्तयामः प्रशिक्षणवर्गं प्रभाविनं कर्तुं एतादृशाः बहवः उपायाः स्फुरेयुः। अस्माभिः तत् प्रशिक्षणवर्गात् पूर्वमपि चिन्तनीयं, प्रशिक्षणवर्गसमये अपि चिन्तनीयं। किञ्च एकस्मिन् विषये अहं पुनः आग्रहं कुर्वन्नपि आसम्, इदानीमपि कर्तुमिच्छामि। किमित्युक्ते नूतनप्रयोगाः, नावीन्यम्। एतस्मिन् वर्षे वयं कियतः अधिकान् नूतनप्रयोगान् कर्तुं शक्नुयाम, इदानीमेव चिन्तनस्य आरम्भः भवतु। व्यवस्थायां, शिक्षणे, अन्यविषयेषु च सर्वत्र नावीन्यम् अपेक्षितम्। तदा गतवर्षे आगतशिक्षार्थी अपि एतस्मिन् वर्षे पुनः नूतनतया प्रेरणां प्राप्तुं शक्नुयात्। नो चेत् सः गतवर्षे एतदेव आसीत् इति, अतः पुनः आगामिवर्षे तृतीयवर्षे नागच्छेत्। एतस्मिन् वर्षे किञ्चित् नावीन्यं प्राप्नोति, तदा सः आगामिवर्षे अपि आगच्छति। अपि च नूतनप्रयोगेण एव विषयवर्धनं भवति, गुणस्तरवर्धनं भवति, अस्माकमपि स्तरः वर्धते। आहत्य प्रशिक्षणवर्गस्य, भाषाबोधनवर्गस्य च स्तरः उन्नेतव्यः, प्रशिक्षकाणां स्तरः उन्नेतव्यः, व्यवस्थायाः स्तरः उन्नेतव्यः, प्रबन्धकानां स्तरः उन्नेतव्यः, शिक्षार्थिनां स्तरः उन्नेतव्यः। तदर्थम् इदानीम् अस्माकं चिन्तनस्य स्तरः उन्नेतव्यः। शिक्षकाणां, कार्यकर्तॄणां, प्रशिक्षकाणां, प्रबन्धकानां भाषास्तरः अपि उन्नतः भवेत्। तदर्थमपि प्रयत्नः भवेत्। एवं चिन्तयति चेत् बहुषु विषयेषु प्रशिक्षणवर्गस्य संख्यावर्धने यथा प्रयत्नः भवति, गुणस्तरवर्धने अपि महान् प्रयत्नः अपेक्षितः, बहुमुखं चिन्तनम् अपेक्षितं, विस्तरेण चिन्तनं करणीयम्। तर्हि एतस्मिन् वर्षे इदानीम् आरभ्य एतद्विषये अधिकम् अवधानं भवतु। अपरः मुख्यः विषयः इत्युक्ते तत्र यथा कथ्यते प्रशिक्षणवर्गात् पूर्वं, प्रशिक्षणवर्गसमये, प्रशिक्षणवर्ग अनन्तरम् इति यथा विषयत्रयमस्ति, विभागत्रयमस्ति,
प्रशिक्षणवर्ग पूर्वं, प्रशिक्षणवर्गे, प्रशिक्षणवर्ग अनन्तरम् इति। प्रशिक्षणवर्ग अनन्तरम् अपि करणीयं बहु किमपि अस्ति। प्रशिक्षणवर्गानन्तरम् आगतः सर्वः अपि स्वस्थानं गत्वा शिबिरचालनप्रशिक्षणार्थी सम्भाषणशिबिरं चालयेत्। भाषाबोधनवर्गार्थी यत्किमपि कार्यं कुर्यात्। यत्किञ्चित् किञ्चित् सः आजीवनं संस्कृतछात्रः, संस्कृतशिक्षार्थी तिष्ठति चेत् न पर्याप्तं, सः संस्कृतकार्यकर्ता भवेत्। अतः सर्वः अपि गत्वा यत्किमपि कुर्यात् इत्येदि अस्ति तर्हि प्रशिक्षणवर्गे तदर्थं तं कथं सज्जीकुर्मः? एकः उपायः बहुषु प्रान्तेषु इदानीं कुर्वन्तः सन्ति यत् वर्गस्य पञ्चमदिनाद् आरभ्य जनपदशः जिल्ला अनुसारं शिक्षार्थिनां मध्ये किञ्चित् मध्याह्नभोजनानन्तरं वा यदा कदापि विरामकाले 10-15 निमेषाणाम् उपवेशनं भवति। प्रतिदिनं 5 दिनानि तत्र चर्चां कुर्वन्ति। गत्वा किं करोति इति, कः एकैकः अपि स्वक्षेत्रं गत्वा किं किं करोति, किं कर्तुं शक्यते, तत्र द्विधा चिन्तनम्। एकस्मात् स्थानात् आगताः बहवः सन्ति चेत् ते बहवः मिलित्वा किं कर्तुं शक्नुयुः सामूहिकरूपेण, एकैकः स्वतन्त्रतया किं किं कर्तुं शक्नुयात्, द्विधा अपि चिन्तनं कुर्वन्ति, द्विधा अपि योजना करणीया। सर्वैः मिलित्वा के कार्यक्रमाः करणीयाः, कथं करणीयाः, तदतिरिच्य एकैकेन स्वयं किं किं करणीयम्। सो तदर्थं 25 इति कार्याणां सूची अपि अस्ति अस्माकं समीपे। तदाधारेण तेभ्यः कल्पना दातव्या। कतिचन कार्याणि सर्वे अपि कर्तुं शक्नुवन्ति, सर्वे करणीयमपि। उदाहरणार्थं वदतु संस्कृतं पुस्तकविक्रयणं, पत्राचारशिक्षणयोजनार्थं छात्रसङ्ग्रहः, संस्कृतभारतीकार्यार्थं धनसङ्ग्रहः, स्वयं धनदानम्, अथवा बालिकाः, युवत्यः, महिलाः चेत् बालकेन्द्रचालनं, ये केपि बालाः भवन्तु, मध्यवयस्काः भवन्तु, प्रौढाः भवन्तु, ये केपि सप्ताहे 1 घण्टां कञ्चित् विद्यालयं गत्वा सरला परीक्षाणां कृते छात्राणां पाठनं, एवं पाठनं कुर्यात् इति। एवम् एतादृशानि कतिचन कार्याणि सर्वेपि कर्तुं शक्नुवन्ति। अपि च सम्भाषणशिबिरं सर्वे कर्तुं न शक्नुवन्ति चेदपि शिबिरानन्तरं यत् अनुवर्तिशिक्षणं भवेत्, पत्रालयशिक्षणं भवितुमर्हति। अनुवर्तिशिक्षणरूपेण वयं 5-6 कार्यक्रमान् निश्चितवन्तः। तत्तत् स्थाने यत् कर्तुं शक्नुवन्ति तत् पत्रालयशिक्षणयोजनायां प्रवेशं कारयित्वा पुनः तेषां साप्ताहिकवर्गः इति, अथवा भाषाप्रवेशः इत्यादि किमपि पुस्तकं स्वीकृत्य भाषावर्गः, साप्ताहिकभाषावर्गः, अथवा सरलसंस्कृतपरीक्षा पुस्तकानां पाठनम्, अथवा गीताशिक्षणकेन्द्रपुस्तकानां पाठनं, बालकेन्द्रम्, एवं कतिचन कार्यक्रमाः सन्ति। अत्र सर्वः अपि सहयोगं कर्तुं शक्नुवन्ति। प्रारम्भिकस्तरे तु सर्वेपि पाठयितुं प्रविष्टसम्भाषणशिबिरः अपि च सर्वेभ्यः भवान् यावत् जानाति तावत् पाठयतु। पुस्तकाधारेण अधिकजनाः पाठयितुं शक्नुवन्ति। अनुवर्तिशिक्षणस्य विषये अपि प्रशिक्षणवर्गे प्रशिक्षणं दातव्यं। सर्वः अपि अनुवर्तिशिक्षणे भागं वहेत्। अपि च यः सम्भाषणशिबिरं चालयति तस्य उत्तरदायित्वं सम्भाषणशिबिरचालनमात्रम् इति न चिन्तनीयं। सम्भाषणशिबिरचालनानन्तरम् अनुवर्तिशिक्षणमपि तेन करणीयम्। अन्येपि कर्तुं शक्नुवन्ति। शिबिरचालनकर्ता शिबिरे यः पाठयति सः अनुवर्तिशिक्षणम् अवश्यं कर्तुं शक्नोति। परन्तु अनुवर्तिशिक्षणं ये तत्र अनुवर्तिशिक्षणे ये पाठयितुं शक्नुवन्ति ते सर्वे सम्भाषणशिबिरं चालयितुं शक्नुयुः इति नास्ति। तथापि एवं सत्यपि एवं सति तर्हि सर्वैः अनुवर्तिशिक्षणे भागः स्वीकरणीयः, परिश्रमः कर्तव्यः। तस्य योजना अपि प्रशिक्षणवर्गसमये
भवेत्। एवं वर्षस्य कार्ययोजना या भवति, प्रतिप्रान्तं वर्षस्य कार्ययोजनां कुर्वन्ति। तस्याः वर्षस्य कार्ययोजनायाः विषये अपि प्रशिक्षणवर्गे सर्वेषां पुरतः विषयः उपस्थापनीयः, सर्वेभ्यः कल्पना दातव्या। तत्रापि संस्कृतसप्ताहस्य विषये, समर्पणदिवसः अथवा भारतीपूजा, भिन्नभिन्नप्रकारेण कार्यक्रमः भवति वर्षे एकस्मिन् दिने। सर्वः अपि संस्कृतकार्यार्थं निधिसमर्पणं कुर्यात्। अतः सः समर्पणदिनकार्यक्रमः, तस्य स्वरूपम्, एवं सर्वः अपि सङ्ग्रहं कुर्यात्। वर्षे एतस्मिन् वर्षे सम्भवतः एवं गृहसम्पर्क अभियानमस्ति, वदतु संस्कृतं पुस्तकविक्रयणमस्ति, व्यापकरूपेण करणीयम् इति, तद्विषये कथनम्। अपि च एतस्मिन् वर्षे प्रान्तसम्मेलनम् अस्ति। प्रान्तसम्मेलनम् इत्युक्ते तत्र तस्य उद्देशः, तत् किमर्थं तत्र के आगच्छेयुः इत्यादीनां विवरणं, सर्वः अपि तदर्थं कार्यकर्तृत्वेन सज्जीकर्तव्यः, तद्विषये कथनं, प्रान्तसम्मेलनविषये, एवं वर्षस्य कार्ययोजना, विशेषकार्यक्रमाः प्रान्तस्य ये सन्ति तद्विषये अपि। पुनः अस्माकं यानि कार्यस्थानानि सन्ति तत्र आवर्षं कथं सक्रियता रक्षणीया इति विषयः। एवं पुनः सङ्घटनात्मकविषयाः, भाषाशिक्षणविषयाः, भाषाशिक्षणविषयाः तत्र प्राधान्येन भवति, अधिकसमयं स्वीक्रियते। परन्तु सङ्घटनसम्बद्धविषयाः, अर्थात् अस्माकं वैचारिकम् अधिष्ठानम्, अस्माकं कार्यपद्धतिः, अस्माकं कार्यक्रमाः, कार्यकर्तुः निर्माणं कथं भवति, कार्यकर्तुः गुणस्वभावः कथं भवेत्, गणरूपेण कार्यकरणं कथं, टीम् वर्क् कथं, एतादृशविषयाणां चिन्तनं, चर्चा किञ्चित् न्यूनं भवति। वक्तारः अपि अस्माकं प्रबन्धकेषु, प्रशिक्षकेषु भाषाविषये वक्तारः यथेष्टं लभ्यन्ते। भाषापाठनं, शिबिरचालनं कथम् इति कथयितारः अपि लभ्यन्ते। परन्तु सङ्घटनविषये वदतु इत्युक्ते, कार्यपद्धतिविषये वदतु इत्युक्ते, कार्यक्रम इत्यादिविषये वदतु, न्यूनाः। अस्माभिः सर्वैः तस्यापि अभ्यासः करणीयः, तस्य सज्जता करणीया। एवम् एतेषु विषयेषु अपि वक्तव्यं। बहुधा प्रशिक्षणवर्गात् पूर्वं या प्रशिक्षणवर्गस्य मार्गदर्शिका इति अस्ति, सा मार्गदर्शिका अपि सर्वैः प्रशिक्षकैः पठिता न भवति, दृष्टापि न भवति क्वचित्। प्रान्तप्रमुखैः व्यवस्था करणीया, चिन्तनीया, यत् तस्य प्रतिकृतिः सर्वः अपि प्रशिक्षकं प्रति, प्रशिक्षकपर्यन्तं गच्छेत् इति सर्वेणापि सा प्रतिकृतिः प्राप्ता स्यात्। अपि च सः वर्गात् पूर्वं पठेत् सम्पूर्णम् एकवारं। गतवर्षस्य अनुभवाः ये सन्ति, लोपदोषाः, तद्विषयेपि पूर्वमेव जानीयात्। एवं प्रकारेण समग्रतया तत्र चिन्तनं करणीयं। प्रशिक्षकैः सज्जैः भवितव्यम्। एवं प्रशिक्षणवर्गात् पूर्वं, प्रशिक्षणवर्गमध्ये, प्रशिक्षणवर्ग अनन्तरम् इति त्रयमपि महत्त्वपूर्णमस्ति। यस्मात् स्थानात् इदानीं प्रशिक्षणवर्गाय, भाषाबोधनवर्गाय भवतु अथवा शिबिरचालनप्रशिक्षणवर्गाय भवतु, यस्मात् स्थानात् शिक्षार्थिरूपेण गच्छन्ति, तेषां विषये, तेषां प्रत्यागमनानन्तरं ते अनुक्षणं कार्ये योजनीयाः इति मत्वा शिबिरचालनप्रशिक्षणवर्गाय गताः आगमनसमनन्तरं शिबिरं चालयेयुः चेत् तर्हि तदर्थं पूर्वमेव इदानीमारभ्य तस्य प्रशिक्षणवर्गोत्तरम् आगमनानन्तरं तेन करणीयस्य शिबिरस्य दिनाङ्कः, समयः, स्थानं सर्वं निश्चित्य प्रचारस्य आरम्भः करणीयः। एवमेव भाषाबोधनवर्गाय गतः अपि आगमनानन्तरं यत्किञ्चित् लघु लघु संस्कृतकार्यं कुर्वन् स्यात् इति तदर्थमपि चिन्तनं करणीयं। कार्यानुगुणं व्यक्त्यन्वेषणं करणीयं, व्यक्त्यनुगुणं कार्यान्वेषणं करणीयम्।
एवम् उभयता चिन्तनम् इदानीमेव आरब्धव्यम्। एवं चिन्तनं पूर्वचिन्तनम् एवं बहुविधं वस्तुतः आवर्षं वयं यत् यत् चिन्तयामः तत्सर्वम् इदानीं चिन्तनीयं भवति। उपवेशनविषये उपवेशनं, सम्पर्कः, संवादः, प्रवासः इत्यादि ये विषयाः सन्ति ते विषयाः अपि अत्र वक्तव्याः। उपवेशनस्य महत्त्वम् अपि जनाः जानन्ति चेदेव पुनः जनाः तत्र आगच्छन्ति, अन्यथा उपवेशनं किमर्थम् आगन्तव्यम् इति चिन्तयन्ति। भवान् वदतु, तत्र यत् चिन्त्यते तत् मां सूचयतु, तदहं करोमि। एवं भवति। एवं वस्तुतः चिन्तयति चेत् बहवः विषयाः एतादृशाः सन्ति येषां विषये इदानीम् उदाहरणार्थम् अस्माकं शिक्षार्थी कश्चन कार्यकर्तृरूपेण कथं परिवर्तितः भवेत्, तदर्थम् अस्माकं योजना का, अस्माकं प्रयत्नः कः, तद्विषये वस्तुतः सम्भाषणशिबिरशिक्षकः अपि चिन्तयेत्। सम्भाषणशिबिरस्य शिक्षकस्य उद्देशः कः इति पृच्छति चेत् अहं पृष्टवान्, भवान् सम्भाषणशिबिरशिक्षकः, भवतः लक्ष्यं किं, भवतः मनसि किमस्ति? स उक्तवान्, अहम् एतस्मिन् वर्षे 5 शिबिराणि चालयित्वा 5 सम्भाषणशिबिराणां द्वारा अहं न्यूनातिन्यूनं 25 जनान् संस्कृतसम्भाषणसमर्थान् करोमि इति उक्तवान्। उत्तमचिन्तनं। सः तथा तु तस्य स्पष्टता आसीत्। 5 शिबिराणि चालयामि तावदेव न, प्रतिशिबिरं 5 जनाः, यद्यपि 20-30 जनाः भागं वहेयुः, न्यूनातिन्यूनं तेषु 5 जनाः भाषणसमर्थाः भवेयुः इति तावत् पर्यन्तं सः चिन्तितवान्। उत्तमचिन्तनं। मम तद्विषये, तस्य विषये आनन्दः अस्ति। परन्तु सः प्रथमसोपानं केवलं चिन्तितवान्, द्वितीयसोपानं न चिन्तितवान्। उद्देशः भवेत् 25 जनाः पुनः शिबिरचालकाः भवेयुः इति। सम्भाषणं पाठयितुं सम्भाषणशिबिरम् अथवा सम्भाषणं पठितुं सम्भाषणशिबिरम्, एतत् सम्भाषणशिबिराय यः आगच्छति तस्य लक्ष्यं। मम लक्ष्यं तत् न। ततः 5 कार्यकर्ता शिबिरचालकाः लभ्येरन् अथवा 2 भवतु, एकस्मात् सम्भाषणशिबिरात् न्यूनातिन्यूनं 2-3 द्वित्राः शिबिरचालकाः उत्पादनीयाः, 10 कार्यकर्तारः उत्पादनीयाः। कार्यकर्ता इत्युक्ते सः शिबिरं न चालयति, अन्यविधकार्याणि करोति। एतत् शिबिरचालकस्य मम लक्ष्यं। तर्हि तत् साधयितुम् एका प्रक्रिया भवति। शिबिरचालनं, शिबिरानन्तरं ते शिक्षार्थिनः कथं पठन्ति, भाषां पठन्ति, उपवेशनम् आगच्छन्ति, अभ्यासवर्गम् आगच्छन्ति, एवम् एका प्रक्रिया भवति। भवन्तः कार्यकर्तृनिर्माणप्रक्रिया इति एतं विषयं पूर्वं भवन्तः श्रुतवन्तः, तत् चित्रं सर्वं भवन्तः दृष्टवन्तः। तां प्रक्रियाम् अपि वयं यदि अन्यान् अवगमयामः तदा तस्य शिबिरचालकाः स्वस्य शिक्षार्थिनः सर्वान् तस्यां प्रक्रियायां नयेयुः। षण्मासकालावधौ एवं सर्वे शिक्षार्थिनः तया प्रक्रियया यदा गच्छन्ति तदा तेषु पुनः केचन कार्यकर्तारः भवन्ति, शिबिरचालकाः भवन्ति। तर्हि एतस्य प्रशिक्षणवर्गस्य योजनायां तावत् दूरं चिन्तनं करणीयम्। तस्य प्रथमकार्यक्रमः एषः प्रशिक्षणवर्गः। या प्रक्रिया भवति, कार्यकर्तृनिर्माणप्रक्रिया, एकं चक्रं भवति, तस्य चक्रस्य आरम्भः इतः भवति। पुनश्च अग्रिमप्रशिक्षणवर्गे एते सर्वे पुनः तां चक्रं तत् चक्रं पुनः चालयिष्यन्ति इति। सो एवं बहुविधं चिन्तनं प्रशिक्षणवर्गविषये करणीयम्। अहं चिन्तयामि एतस्मिन् वर्षे अस्माकं प्रान्ते सर्वेपि प्रशिक्षणवर्ग प्रबन्धकाः, प्रशिक्षकाः च गम्भीरतया चिन्तयेयुः एतद्विषये। अहं वस्तुतः
कतिचन एव बिन्दून् अहम् अत्र इदानीं भवतां पुरतः उपस्थापितवान्। चिन्तनीयविषयाः इतोपि बहवः सन्ति। भवन्तः जानन्ति यत् मार्गदर्शिका पुस्तकं पठन्ति चेत् तत्र सन्ति एव। यद्यपि तत्र विषयाः अधिकाः दत्ताः, मार्गदर्शिका पुस्तके यावन्तः विषयाः सूचिताः तान् सर्वान् विषयान् 10 दिनेषु वयं स्वीकर्तुं न शक्नुमः। तत्र अधिकाः विषयाः दत्ताः, परन्तु तेषु अनिवार्याः विषयाः इति के इति उपविश्य भवद्भिः चिन्तनं करणीयम्। एते मिनिमम् आवश्यकाः इति। शिबिरचालनं तत्र भाषाविषये प्रशिक्षणं तत्र अधिकं कर्तुं न शक्येत। भाषाबोधनवर्गे भवेत्, परन्तु शिबिरचालकप्रशिक्षणे अथवा शिबिरचालनप्रशिक्षणे भाषाविषये अधिकं कारयितुं समयः पर्याप्तः न भवेत्। वयं चित् चन पाठबिन्दुं पाठयन्तः 10 दिनानि यापयामः चेत् पुनः अन्यत् किमपि न भवेत्। अतः एतादृशबिन्दवः, भाषाविषयकबिन्दवः कियत् पर्यन्तं स्वीकरणीयाः इति विषये अपि चिन्तनं करणीयं। तदपेक्षया कार्यकर्तृदृष्टिः, भाषादृष्टिः अपेक्षिता, भाषाशिक्षणम् आवश्यकं, तत् न्यूनीकरणीयम् इति आशयः। इदानीं तस्य प्रतिशतं कथं भवेत् इति अहमपि न चिन्तितवान्। इदानीं भाषावर्गः, प्रशिक्षणवर्गः। शिबिरचालनप्रशिक्षणवर्गे पाठनं कथम् इति विषये, भाषावर्गे भाषा मुख्यबिन्दुः। सो उभयत्रापि तत्तत् भाषावर्गे भाषाविषयः सम्पूर्णवर्गस्य 50% समयं स्वीकरोति चेत्, शिबिरचालकप्रशिक्षणवर्गे शिबिरचालनविषये 50% वर्गसमयं स्वीकरोति चेत्, उभयत्र अपि अवशिष्ट 50% समयः सङ्घटनविषये, कार्यविषये, वर्षस्य कार्ययोजनाविषये, कार्यकर्तृविषये एवं एतादृशेषु विषयेषु प्रेरणासम्बन्धे अपि अवशिष्ट 50% समयः भवेत्। प्रेरणा वस्तुतः वर्गम् आगतस्य शिक्षार्थिनः प्रेरणा कथं भवति इति एतद् अवगन्तुं प्रशिक्षकाः, वयं प्रथमवर्गं यदा गतवन्तः तदा कुतः कुतः प्रेरणां प्राप्तवन्तः इति एकवारं स्मरामः। बौद्धिकैः प्रेरणा भवति, कथाभिः प्रेरणा भवति, महापुरुषाणां जीवनचरितश्रवणेन अथवा घटनानां श्रवणेन प्रेरणा भवति। एतत् सर्वम् औपचारिकसत्राणां माध्यमेन, एतादृशसत्राणां माध्यमेन प्रेरणा इति विषयः। द्वितीयम्, आहत्य वर्गस्य वातावरणं, वर्गस्य व्यवस्था, वर्गस्य भित्तयः अथवा एवम् एतादृशं वातावरणं, कार्यक्रमाः, व्यवस्था इत्यादीनां द्वारा प्रेरणा इति द्वितीयविषयः। तृतीयविषयः, प्रशिक्षकप्रबन्धकाणां व्यवहारः, तेषां जीवनं, तेषां परिश्रमः, तेषां धावनं तत्र वर्गे, ते कथं सन्ति इति, तेन प्रेरणा भवति। वस्तुतः अग्निसमीपं गच्छति चेत् औष्ण्यम् अनुभूयते, अन्यत्र कुत्रापि औष्ण्यं न अनुभूयते। एवं प्रशिक्षकाः वयम् अग्निसदृशाः स्मः तर्हि अस्माकं समीपे ये आगच्छन्ति ते अपि अग्निं प्राप्नुवन्ति, ते अपि औष्ण्यं प्राप्नुवन्ति। स्वयम् अस्माभिः तथा प्रेरणास्रोतवद्भिः भवितव्यं, प्रेरणापुञ्जैः भवितव्यं, प्रखरप्रेरणाज्वालाभिः भवितव्यं।
तदा शिक्षार्थिनः अपि प्रेरणां प्राप्नुवन्ति। अस्माकं व्यवहारः, अस्माकं सम्भाषणरीतिः एकैकमपि प्रेरणाप्रदं भवेत् इति सः तृतीयः विषयः। चतुर्थः विषयः, कतिचन प्रेरणादायकविशिष्टकार्यक्रमाः भवितुमर्हन्ति। यथा भारतीपूजा कार्यक्रमः, अन्तिमदिने भारतमातापूजनकार्यक्रमः, अथवा प्रतिदिनं सायं किञ्चित् कालं मौनं, भारतमातुः चित्रस्य पुरतः दीपं केवलं प्रज्वाल्य तत्र भजनम्, एकं द्वयं त्रयं भजनं सर्वे गायन्ति। तदनन्तरं केवलं सिक्त तत् वर्तिकादीपः प्रकाशः भवति, अन्यविद्युद्दीपाः सर्वे निर्वाप्यन्ते। तस्मिन् वर्तिकादीपप्रकाशे सर्वे मौनं चिन्तनं कुर्वन्ति। तत्र मन्दध्वनिना किमपि प्रेरणागीतं स्थापयति। रचयामो नवमितिहासम् इत्यादि तद्वा अथवा यत्किमपि अस्माकं बहूनि प्रेरणाप्रदगीतानि सन्ति, मन्दध्वनिना स्थापयति। तत् पूर्णं ते शृण्वन्ति, एकैकदिने एकैकगीतम् एवं मौनं शृण्वन्ति इति वा, अथवा किञ्चित् वयमेव प्री रेकार्डेड् तत् सज्जीकुर्मः। एतस्मिन् वर्षे नवप्रयोगरूपेण महापुरुषवाक्यानि, एतादृशानि प्रेरणादायकवाक्यानि, महापुरुषः यदि विवेकानन्दः एतदुक्तवान्, यदि 100 युवकाः एवं अयसः किमपि वाक्यमस्ति, यथा भवन्ति चेत् एतत् कर्तुं देशं परिवर्तयितुं शक्यते इति यदुक्तवान्, सः तदा कथं केन ध्वनिना उक्तवान् स्यात्, केन तया रीत्या एव रेकार्ड् कृत्वा स्थापयामः। विद् आडियो रेकार्डिङ्ग् समयेपि प्रतिध्वनि इको इफेक्ट् सर्वं दत्वा रेकार्ड् कर्तुं शक्यते। तद्वत् सर्वं कृत्वा तत्र श्रावयामः। 3 निमेषं मौनस्य अन्ते उदाहरणार्थं प्रातः एकात्मतास्तोत्रं भवति, प्रातस्मरणं भवति, प्रातस्मरणानन्तरं किञ्चित् कालं ध्यानं कुर्वन्ति, अनन्तरम् एतादृश अथवा आरम्भे एकं वाक्यं किमपि श्रावयामः प्री रेकार्डेड्, 2 निमेषं मौनं, तदनन्तरं पुनः किमपि एकं वाक्यम् एतादृशं प्रेरणावाक्यं शृण्वन्ति। 10 दिनानि एवं भवति, प्रातः सायं च सन्ध्याकाले, उभयसन्ध्याकाले एतादृशं किमपि, एवं सर्वं नूतनप्रयोगमपि कर्तुं शक्यते। एवं प्रेरणा शिक्षार्थिनाम् अधिकतर महत्तर प्रेरणार्थं चतुर्थ उपायः मया सूचितः। एतादृशविशिष्टकार्यक्रमाः इति प्रेरणाप्रदकार्यक्रमाः नूतनाः भवितुमर्हन्ति। अन्तिमदिने भारतीपूजानन्तरं भारतमातुः सम्मुखे 15 निमेषान् यावत् सर्वे मौनम् उपविश्य अन्ते किञ्चित् अहं किं करोमि इति, अथवा एतत् करोमि संस्कृताय इति कमपि सर्वः अपि एकैकं सङ्कल्पं करोति। तं सङ्कल्पं तत्र लिखित्वा स्थापयित्वा गच्छति इति भवितुमपि अर्हति। अथवा सङ्कल्पं तत्र लिखितं सः स्वसमीपे स्थापयति इत्यपि भवितुमर्हति। किमर्थमित्युक्ते कार्यक्षेत्रे अपि तेन मध्ये मध्ये तत् द्रष्टव्यम् इति, एतदर्थम् एवम् उक्त्वा एव लिखतु इति। अन्येभ्यः दर्शनीयमिति नास्ति, परन्तु भवतः समीपे तद् लिखितं भवेत्, अयं मम सङ्कल्पः इति। 10 वर्षानन्तरं 20 वर्षानन्तरं तद् भवतः प्रेरणा ये भवेत्, अहं तदा एवं सङ्कल्पं कृतवान् इति। तद् भवतः जीवने एकस्थायी मूल्यवत् पत्रं भवितुमर्हति इति तं वदामः। अथवा प्रशिक्षकाः एव एतादृशप्रेरणावाक्यानि लिखित्वा यच्छन्ति सुन्दरतया। नूतनप्रयोगः एतस्मिन् वर्षे भवितुमर्हति, अद्यपर्यन्तं न कृतम् इति। किमित्युक्ते प्रशिक्षकः अथवा गणप्रमुख तत्र गणाः भवन्ति, एकैकगणस्य एकैकप्रमुखः भवति, शिक्षकः प्रशिक्षकः, सः अथवा प्रशिक्षणप्रमुखः अथवा वर्ग
शिबिरकार्यवाहः शिबिराधिकारी इति यः भवति सः अथवा कस्यचन संस्कृतज्येष्ठः तस्य नाम्ना सर्वस्मै अपि एकं पत्रम् अन्तिमदिने दीयते। तस्मिन् पत्रे किं किं करणीयम् इत्यादि किमपि कतिचन प्रेरणवाक्यानि सन्ति। अन्तिमदिने सर्वस्मै अपि एकं पत्रं तत् तादृशं सुन्दरं भवेत्, न केवलं विषयवस्तु, न केवलं अक्षराणि, अपि तु तस्य सज्जा, तस्य पत्रं परितः तत्र किञ्चित् सुन्दर चित्राणि इत्यादि लिखितानि इत्यादि इत्यादि तस्य सज्जा कृता, सौन्दर्यं तत्र कल्पितं, तादृशपत्रं दत्तम्। उक्त्वा दीयते शिक्षार्थिने एतद् भवता मध्ये मध्ये पठनीयम् इति। निश्चयेन तत् सः पत्रं जीवनपूर्णं स्थापयेत् स्वसमीपे। तत् मध्ये मध्ये पठनस्य तत् प्रेरणायै भवेत्। एवमपि सर्वेभ्यः समानं पत्रमपि भवितुमर्हति, अथवा एकैकस्मै एकैकं पृथक् पृथक् पत्रं तस्य अनुगुणं तादृशविषययुक्तं पत्रं। बालः चेत् एकविधं पत्रं, ज्येष्ठः चेत् अन्यविधपत्रम्, अपि च सः किं कर्तुं शक्नोति तत् तत्र निर्दिष्टं भवति। एवं किमपि दातुं शक्नुमः, स्मरणिका इव, तस्य एक पर्सनल् टच् भवति, वैयक्तिकसम्बन्धः भवति। एवं सर्वं भिन्नभिन्न उपायैः शिक्षार्थिनां महत्तरप्रेरणार्थं, स्थायीप्रेरणार्थम् उपायाः भवितुमर्हन्ति। अस्माभिः तादृश उपायाः अपि चिन्तनीयाः। आहत्य एतस्मिन् वर्षे अस्माकं प्रशिक्षणवर्गः पूर्वप्रशिक्षणवर्गभिन्नः भवेत्, अपूर्वः भवेत्, अकृतपूर्वः भवेत्, अन्यप्रान्तेषु अनुकरणयोग्यः भवेत्। वस्तुतः एतस्मिन् वर्षे सर्वेषु प्रान्तेषु कार्यकर्तॄणाम् एवं प्रयत्नः भवेत् यत् अन्यराज्याणाम् अपेक्षया, पूर्ववर्षाणाम् अपेक्षया वयं समीचीनतरं कुर्याम इति प्रयत्नः भवेत्। देशे एव मम प्रान्तस्य प्रशिक्षणवर्गः प्रथमस्थानं प्राप्नुयात्, तथा वैशिष्ट्यानि स्युः, तथा नावीन्यं स्यात्, तथा प्रभावकारिणी स्यात्, तथा तत्र उपयोगी भवेत्। मूल्याङ्कनं कृतं चेत् 6 मासानन्तरं प्रशिक्षणवर्गस्य मूल्याङ्कनं क्रियते चेत् कथं मूल्याङ्कनं करणीयं, वर्गे कति जनाः आगताः, तत्र गुणवत्ता कीदृशी आसीत्, व्यवस्था कथम् आसीत्, न्यूनताः कियत् न्यूनाः, उत्तमं किं, नवीनप्रयोगाः के एतदेतद् सर्वम् अवलोकनस्य एकः भागः मूल्याङ्कनस्य। तत् प्रशिक्षणवर्गसमनन्तरं क्रियमाणं। 6 मासानन्तरं प्रशिक्षणवर्गार्थिषु कति जनाः कार्यकर्तारः अभवन्, कति जनाः भाषाभ्यासम् अनुवर्तयन्तः सन्ति, कार्याणि कुर्वन्तः सन्ति, शिबिरं चालयन्तः सन्ति इति तत् मूल्याङ्कनस्य द्वितीयमापदण्डः 6 मासानन्तरं करणीयः। एवं प्रशिक्षणवर्गस्य साफल्यचिन्तनसमये, अवलोकनसमये, मूल्याङ्कनसमये उभयमपि प्रशिक्षणवर्गसमनन्तरम् एकवारं मूल्याङ्कनं क्रियते, करणीयं, 6 मासानन्तरम् एकवारं करणीयं, तथा यदि करणीयं द्वितीयमापदण्डमपि मनसि निधाय, प्रशिक्षणवर्गस्य द्वितीयमापदण्डमपि मनसि निधाय वयमिदानीं वर्गस्य सज्जतां कुर्मः। अपि च देशे एव उभयमापदण्डयोः अपि मम प्रान्तस्य प्रशिक्षणवर्गः, मम प्रान्तस्य भाषाबोधनवर्गः प्रथमस्थानं प्राप्नुयात् इति अनया दृष्ट्या वयं सर्वे अपि प्रयत्नं कुर्मः। जय बजरंगबली।